Start. श्रीचन्द्रमौळीश्वराय नमः। ॐ श्रीकामाक्षी देव्यै नमः। जय जय श्री कामगिरीन्द्रनिलये। जय जय श्री कामकोटिपीठस्थिते। जय जय श्री त्रिचत्वारिंशत्कोण श्रीचक्रान्तराळ बिन्दुपीठोपरिलसत् पञ्चब्रह्ममय मञ्चमध्यस्थ श्री शिवकामेश वामाङ्कनिलये। जय जय श्री विधिहरिहर सुरगणवन्दित चरणारविन्दयुगले। जय जय श्रीमद् रमावाणीन्द्राणि प्रमुखरमणी करकमलसमर्पित चरणकमले। जय जय श्री निखिल निगमागम सकल संवेद्यमान विविध वस्त्रालंकृत हेम निर्मित अनर्घभूषण भूषित दिव्यमूर्ते। जय जय श्री अनवरताभिषेक धूपदीप नैवेद्यादि नानाविधोपचारैः परिशोभिते। जय जय श्री श्री काञ्चीनगर्यां द्वात्रिंशद्धर्मपरिपालनार्थं स्थापित हेमध्वजालङ्कृते। जय जय श्री सकलमन्त्रतन्त्रयन्त्रमय पराबिलाकाशस्वरूपे। जय जय श्री काञ्चीनगर्यां कामाक्षी इति प्रख्यातनामाङ्किते। जय जय श्री महा त्रिपुरसुन्दरी बहुपरा।